हरिप्रथमध्यात्मम् आमहासंहितादित्यादेव असादिलोकम् पृथ्वीपूर्वरूपम् चौरुत्तररूपम् आकाशसन्धिः वायुसन्धानम् इत्यभिलोकम् अनादिज्योतिषम् अग्निपूर्वरूपम् आदित्यमुत्तररूपम् पापसन्धिः वैद्युतसन्धानम् इत्यभिज्योतिषम् असादिविद्यम् आचार्यपूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः वचनसंसन्धानम् इत्यभिज्योतिषम् असाधिव्रजम् आलापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रवचनकम् सन्धानम् इत्यधिविवचनम् असाध्यात्मम् अधराहनुपूर्वरूपम् उत्तराहनुरुत्तररूपम् वाग्सन्धिः जिह्वासन्धानम् नेता महासगृंहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवच्चसेनाम्येन लोकेन यच्छन्दसा वृषभो स्वरूपः चन्द्रोऽप्यमृता सम्भवूव समेन्द्रो मेधया कृणोतु अमृतस्य देवधारणो भूयासम् शरीरम् मे विचर्षणम् जिह्वा मे मधुमत्वा कर्णाभ्या भूरि विश्रुवम् ब्रह्मण कोशो दिवेदयाविहितः श्रुतम् मे गोपाय आवहन्ति वितन्वाना कुर्वाणाचीरमात्मनः स्वासागुम्भैव मगावच्च अन्नपाने च सर्वदा ततो मे श्रीमावः सोमशा पशुभिग्रह स्वाहा आमायन्तु ब्रह्मचारिण स्वाहा यशो जने सानि स्वाहा त्रयान्वस्य लोगानि स्वाहा त्वन्त्वा भगप्रविशानि स्वाहा सा भगप्रविश स्वाहा तस्मिन् महर्षशाके निभगाधम् वैमृजे स्वाहा यथा भक्रवधायन्ति यथा वासाहत्ययम् एवम् माम् ब्रह्मचारिणः भातरायन्तु सर्वदत्वा प्रतिवेशो गित्वा भागित्वा मध्यत्वा भूर्भुवश्च धरिति वाहृदयः महत्मैताद्वभुभि भागमस्य प्रवेशयते महति स ब्रह्म स आत्माञ्जादेवताः भूरिति वा अयम् लोकः भुवनित्यन्तरिक्षम् सभरित्यभो लोकः महायित्यादित्यः आदित्येन वामसर्वे गोकाहीयन्ते भूरिति वै अग्निः भुवनिति वायुः सुभरित्यादित्यः महयिति चन्द्रमाचन्द्रमसर्वाणि ज्योतिगुम् शिमहीयन्ते भूरिति वारुतः भुवयिति सामानि
सुभरियोगे मगयि ब्रह्मा ब्रह्मणा वाव सर्वे कर्तामहीयन्ते भूरिति वै प्राणः भुवयश्च पानः सुभरिति ज्ञानः महयित्यनम् अन्येन वाव सर्वे प्राणामहीयन्ते तावायेतश्चतुर्धा चतस्वश्चतस्रो या हृदयः आयो वेद सवेद ब्रह्म सर्वेऽस्मै देवा हरिमा वहन्ति स य एषोऽन्तरङ्गमाकाशः तस्मिन्नयम् पुरुषो ओमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तनैवावलम्बरे तेन्द्रयोनिः यत्रासौ विपत्सते जपोष्यशीषकपाले भूरिध्यग्नौ कति तिष्ठति मयि वायौ सुभरित्यादित्ये महयि ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसत्पतिम् वाक्पतिश्चक्षुष्पतिः सोऽक्रमदिर्विज्ञानपतिः ये दत्ततो भवति आकाशशरीरम् ब्रह्मा वर्षात्मप्राणारामन आनन्दम् शान्तिसमृद्धमृतम् इति प्राचीनयोज्योभास चतुर्यन्तरिक्षम् च दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपोषधयो पदय आकाश आत्मा इत्यधिभूताम् असाध्यात्मम् प्राणो ध्यानोपानसमानः चक्षुस्तोत्रम् मनोपाके वर्जन्मवारुन्धग्रन्थावासिमज्जा एतदधिविदायर्गिरवोचते पान्तम् वा सर्वम् पान्तेनैव वा स्वर्गर्कृणोतीति ओमिति ब्रह्मा ओमितीदम् सर्वम् ओमित्येतदनुविः भवाभ्यो श्रावयेत्या श्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि सगुंस्यन्ति ओमित्यद्भर्यो प्रतिगरम् प्रतिगृणाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहो समनुजानाति ओमिति ब्राह्मण चन्नाः ब्रह्मोपा प्रवानीति ब्रह्मैवोपाप्नोति पञ्चस्वाध्यायप्रवचने च सत्यम् च स्वाध्यायप्रवचने च स्वाध्याय प्रवचने च स्वाध्याय प्रवचने च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रम् च स्वाध्याय प्रवचने च अभिधयश्च स्वाध्याय प्रवचने च मानुषम् च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचारीतरः तप इति तपो नित्यः पौरुधिष्ठिः
स्वाध्याय प्रवचने चेति नाको मौद्गल्यः तद्विदवः तद्विदवः अहम् वृक्षस्य रेरिव केत्ते पृष्ठम् गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुम् सवक्षसम् सुमेधा अमृतो इतः इति त्रिशङ्को वेदानुवचनम् वेदमनोज्ञाचारोदेवादिनमनुषास्ति सत्यम् वद धर्मम् चर स्वाध्यायात्मदः य प्रियम् धनमागृत्य प्रजादन्तुम् सत्यान्न प्रमदिधव्यम् धर्मान्न प्रमदिधव्यम् जलान्न प्रमदिधव्यम् भूत्यैन प्रमदिधव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदिधव्यम् देवपृदुकाव्याव्यान्न प्रमदिधव्यम् मातृदेहो भव पितृदेहो भव आचार्यदेहो भव अतिथिदेहो भव कान्यनवज्ञानि कर्माणि तानि सेवितव्यानि नो इतराणि ्यपाकदुर्भुजलितानि तानि त्वयोपाद्यानि नो इतराणि एके चास्पत्रेयागुंसो ब्राह्मणाः तेषाम् त्वया धनेन प्रस्वदिदव्यम् श्रद्धया धेयम् अश्रद्धया धेयम् प्रिया धेयम् धियाधेयम् धियाधेयम् संविदाधेयम् अत यदि ते कर्म विचिकित्सा वा सगिचिकित्सा वा स्यात् एतत्र ब्राह्मणा संवर्षिणः युक्ता युक्ताः अलोक्या धर्मकर्मा स्युः ेषु ये तत्र ब्राह्मणाः युक्ता युक्ताः एष आदेशः एष उपदेशः एष वेदोपनिषत् एतदनुशासनम् एवमुपाधितव्यम् एवमुदैतदुपास्यम् शर्णो मित्रस्यम् वरुणः शर्णो भवत्वरिह वा शह्न इन्द्रो बृहस्पतिः शह्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मादि त्वमेव प्रत्यक्षम् ब्रह्मावादिशम् कृतमवादिशम् सत्यमवादिशम् भण्डारम् ॐ शान्ति शान्ति शान्तिः शुद्धविज्ञानघनस्वरूप विज्ञानमिश्राणमठनेक्षम् मयानिधिम् एवम् हयग्रे मम प्रपद्येः स्वतन्त्रम् भगवदन्तेकटेशमः सर्वावकाश्य स्वयम् श्रीसंश्रेण समुत्पदक्षणरसः श्रीशस्त्रदातो महान् निर्दिष्ठेन महापथेन सुतमः तेषाम् प्रसादानुभूत् तीर्थम् दत्तशुभम् प्रकाशयतु नः
तस्मा
यत्पुरुषं च ददु कथिता प्रकल्पयन् मुखं किमस्य कौ भागो का भूरोपाद उच्येत ब्राह्मणो प्रमुखमासीत् बाहुराजन्यः भूतस्य यद्वैश्यः पद्मं शूद्रो अजायत चन्द्रमा परसो जातः चक्षो सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यामासीदन्तरिक्षम् श्रीष्णोद्योत्तमवर्तन पद्भ्याम् भूमिदिशस्वरोत्रा तथा लोकाग्म् अकल्पयन् वेदागमेदम् पुरुषान्तम् आदित्यवसन्तमस्तुभारे सर्वाणि रूपाणि पृच्छनीय नामानि कृत्वाभिव धनुरास्ते पुरस्ताद्यमुदा चक्रम्र विद्वान् प्रतिशच्च तत्र तमेवम् विद्वानमृतयिकसन्तायनाय विद्यते यज्ञेन यज्ञमयजन्तदेवानि धर्माणि प्रथमान्यासन् जगनाखम् महिमानम् ते यत्पूर्वे साध्यासन्ति देवाः अभ्यस्सम्भूतपृथुव्यैरथाश्च विश्वकर्मणः समवर्तताधि प्रत्यक्षाविदधूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदागमेदम् पुरुषम् महान्तम् आदित्यवर्णम् समथ परस्तात् त्वमेवम् विद्वानमृत इग भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चे अन्तः अजायमानो बहुधा विधायते अस्य धीरा परिधानम् किशोरम् ीनाम् मदनिच्छन्ति वेदतः यो देवेभ्यादपति यो देवानाम् पुरोहितः पूर्वो यो देवे यो जातः नमो रुचाय ब्राह्मये रुचम् भावम् जनयन्तः देवाग्ने तद ब्रुवन् यस्यैवम् ब्राह्मणो विद्यात् तस्य देवागण्वदे लिङ्गदे लक्ष्मी च पत्न्यौ होरात्रे पार्श्वे नक्षत्राणि रूपम् निषाणम् देवम् विश्वाक्षम् विश्वसम्भुवम् विश्वम् नारायणम् देववक्रम् परमम् प्रभुम् विश्वतः परमौ नित्यम् विश्वम् नारायणकुम् विश्वदेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वत्यात्मेश्वरम् सारस्वरगुम् शिवमच्युताम् नारायणम् आख्येयम् आत्मानम् परायणम् नारायणपरम् नारायणपरः नारायणपरो ज्योतिरात्मा नारायणपरः यत्र किञ्चित् जगद्यस्मिन् दृश्यते श्रूयते विवा अन्तर्बहिष्यत सर्वम् याव्यायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रे विश्वसम्भुवाम् पद्मकोशप्रदीकाशकुम् चाप्यधोमुखम् अधोरीत्या विदस्यानुसुनाव्यामुपतिष्ठति हृदयम् तद्विजानीयात् विश्वस्यायतनम् महति सन्ततगुम् शिराभिस्तुलम् पद्याकोशतम् अस्यान्तेषु शिरगुम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्ने विश्वाचिर्विश्वतो मुखः ग्रभुग्विभजम् निक्षन्नाक्रमजरः कविः सन्तापय निष्पम् देहवापादसकम् तस्य मध्ये अनियोः द्वा व्यवस्थितः यतो यदमध्यस्तान् एव भास्वरा जीवारशुकवत् तन्वी गीताभाद्यानुपमा तस्याचिकाया मध्ये परमात्मा व्यवस्थितः
ब्रह्मा सदिवसेन्द्र अक्षर परमस्वराद हृदगुं सत्यं परं ब्रह्म पुरुष सपिङ्गलम् ऊर्ध्वरे संविरूपाक्षम् रूपाय वै नमः ओम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ओम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् विष्णानुगम्भीर्याणि चम्यपार्थिवाणि विभवे रजागुन्ति वाक्षराय सदस्तम् विचक्रभाणस्त्रेधोरुगाय विष्णो विष्णमधि विष्णो चक्रे श्रो विष्णो सूरसि विष्णो तवमधि विष्णवे त्वा दातुम् यज्ञाय दातुम् यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगादुदेशजम् तन्नो अस्तु द्विपदे संशदुष्पदे ॐ शान्ति शान्ति शान्तिः கிழக்கனாரொட்டே கண்ணலறிய திராளே மரணா நீராடவாராய் ஆய்ச்சியெல்லாரும் கூடி அழைக்கவும் நான் முறை தந்த நாரத்தில் பூரித்து வைத்தேன் வாய்த்த புகழ் மணிவண்ணாடைய வஞ்சகத்தே மகன் குண்டை வைத்தானேஜையும் நாடு காங்கும் அஞ்சனமும் கொண்டு வைத்தேன் அகாரம் பாலில் கலந்து கண்ணை புரட்டி விழுத்து செய்யும் திருமணி போலே கண்ண வழங்கிய நம்பி பாம்பை கிறிஸ்துராய் போலும் நம்பி நீ பிறந்த திருநாள் திரு நீராட வேண்டும் யாரா ஓடாதே வாராந்த பொன்னே காண பெரிது முகப்ப ஆகிலும் கண்டால் படிப்பின்னை கவனித்திருக்கும் மாணிக்கவே என் மணியே நீ வாராய் கண்ணதிரானை உகந்து ஆர்மலி பொங்கைய சோதை மஞ்சரமாட்டிய வார்த்தை சொன்ன பாடல் ஈ மலி சந்தமிழ் வல்லாருமிழறேன்னதிரானை உகந்து ஆர்மலி பொங்கைய சோதை மஞ்சரமாட்டிய வார்த்தை புதுவை மனிதன்
சுவாமி அந்த பெருமாள் சேவை இன்னொரு தடவை கொஞ்சம் பெருமாள் சேவை பண்ணி வச்சிருந்த அது கேமரா இதுவா இருந்தது அடிய பெருமாள் சேவை வீடியோ போயிருக்கு சுவாமி பரம பாக்கியம் சொல்லுங்க ரொம்ப கிளியரா இருந்தது இன்னைக்கு ரெண்டுமே திருமஞ்சன வீடியோ ஆடியோ ரொம்ப நல்லா இருந்தது ஜோரா